नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं सप्तपञ्चाशः सर्गः। रामप्रत्यागमनम्। राक्षसं मृगरूपेण चरन्तं कामरूपिणं निहत्य रामो मारीचं तूर्णं पतिनिवर्तते। तस्य सन्त्वरमाणस्य द्रष्टुकामस्य मैथिली क्रूरस्वनोदगोमायुः विननादास्य पृष्ठतः। स तस्य स्वरमाज्ञय दारुणं रोमहर्षणं चिन्तयामास गोमायः स्वरेण परिशङ्कितः। अशुभं पदमन्येहं गोमायुर्वाशते यथा स्वस्ति स्यादपि वैदेह्याः राक्षसैर्भक्षणं विना। मारीचेन तु विज्ञाय स्वरमालक्ष्य मामकं विकृष्टं मृगरूपेण लक्ष्मणः शृणुयाद्यदि। ससौमित्रिस्वरं श्रुत्वा तां च हित्वा च मैथिलीं तयैव प्रहितक्षिप्रं मत्सकाशमिकैष्यति। राक्षसैः सहितैर्नूनं सीताया ईप्सितो वदः काञ्चनश्च मृगो भूत्वा व्यपनीयाश्रमात्तु मां। दूरं नीत्वा तु मारीचः राक्षसो भूच्चराहतः। हा लक्ष्मण हतोऽस्मीति यद्वाक्यं व्याजहारः। अपि स्वस्ति भवेद्द्वाभ्यां रहिताभ्यां मया वने। जनस्थाननिमित्तं हि कृतवैरोऽस्मि राक्षसैः। निमित्तानि च घोराणि दृश्यन्तेत्य बहूनि च। इत्येवं चिन्तयन् रामः श्रुत्वा गोमायुनिस्वनम् आत्मनश्चापनयनात् मृगरूपेण रक्षसा आजगाम जनस्थानं राघवः परिशङ्कितः। तं दीनमानसं दीनम् आसेदुर्मृगपक्षिणः सव्यं कृत्वा महात्मानं घोरां च ससृजुस्वरान्। तानि दृष्ट्वा निमित्तानि महाघोराणि राघवः न्यवर्ततादत्वरितः जवेनाश्रममात्मनः। स तु सीतां वरारोहां लक्ष्मणं च महाबलम् आजगाम जनस्थानं चिन्तयन्नेव राघवः। ततो लक्ष्मणमायान्तं ददर्श विगतप्रभं। ततो विदूरे रामेण समीयाय स लक्ष्मणः विषण्ण सुविषण्णेन दुःखितो दुःखभागिना। सञ्जगर्हेत तं भ्राता दृष्ट्वा लक्ष्मणमागतं। विहाय सीतां विजने वने राक्षससेविते गृहीत्वा च करं सव्यं लक्ष्मणं रघुनन्दनः। उवाच मधुरोदर्गम् इतं वचनमार्तवद्। अहो लक्ष्मण गर्ह्यं ते कृतं यस्त्वं विहाय तां सीतामिहागतः सौम्य कच्चित् स्वस्ति भवेदिह। न मेऽस्ति संशयो वीर सर्वथा जनकात्मजा। विनष्टा भक्षिता वापि राक्षसैर्वनचारिभिः अशुभान्येव भूयिष्ठं यथा भ्रातुर्भवन्ति मे। अपि लक्ष्मण सीतायाः सामग्र्यं प्राप्नुयावहे जीवन्त्या पुरुषौ व्याघ्र सीताया जनकस्य वै। यथा वै मृगसङ्गाच्च गोमायुश्चैव भैरवं भाषन्ते शकुनाच्चापि प्रदीप्तामभितो दिशम्। अपि स्वस्ति भवेत् तस्याः राजपुत्र्या महाबल।
इदं हि रक्षो मृगसन्निकाशं प्रलोभ्य मां दूरमनुप्रयादं हतं कथञ्चित् महताश्रमेण स राक्षसो भून्म्रियमान एव मनच्च मे दीनमिह प्रकृष्टं सक्षुच्च सव्यं कुरुते विकारम् असंशयं लक्ष्मण नास्ति सीता हृता मृता वा पतिवर्तते वा। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे रामप्रत्यागमनं नाम 57 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।